वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः महोदय। धन्यवादः महोदय। विभूति महोदय, भवान् करोति वा? उदाहरणार्थम् अत्र फलं पतति इति अस्ति, तस्य निजन्तरूपं किं भवति इति वक्तव्यम्। अत्र वानरः फलं पातयति। वानरः फलं पातयति। अस्तु, अग्रिमवाक्यं करोतु भवान्, तदनन्तरं रुक् महोदय। प्रकोष्ठः मार्जयति कर्मकारः। कर्मकारः प्रकोष्ठः मार्जयति ऑलरेडी देयर। मार्जयति मार्जयति एव। तत्र निजन्तरूपमपि मार्जयति एव, अनिजन्तरूपमपि मार्जयति एव। चुरादिगणस्य धातुः चुरादिगणे स्वार्थे निच् प्रेरणार्थे निच् रूपद्वयमपि समानमेव भवति। अर्थे एव भेदः, अतः मार्जयति एव। किन्तु तत्र प्रकोष्ठः प्रकोष्ठम् इति भवति। प्रकोष्ठम्। प्रथमवाक्ये फलं नपुंसकलिङ्गपदम्। नपुंसकलिङ्गे प्रथमा विभक्ति द्वितीया विभक्ति रूपं समानं भवति। अतः एव वानरः द्वितीया विभक्त्यामेव कर्मपदमेव तत्र अस्ति, फलम् इति अस्ति। तत्र प्रकोष्ठः द्वितीया विभक्ति प्रकोष्ठम्। सम्पूर्णवाक्यं वदतु। कर्मकारः प्रकोष्ठं मार्जयति। सम्यक्। रुकु महोदय। अहं वदामि श्लोकः। रुकु महोदये, तदनन्तरं भवान् तादृशं कुर्मः। श्लोकः स्मरति शिक्षिका। ओके। शिक्षिकां श्लोकं स्मारयति। शिक्षिकां न शिक्षिका। ओके, शिक्षिकी श्लोकं स्मारयति, परन्तु ओके अंडर्स्टूड। शिक्षिका श्लोकं स्मारयति। सुबु महोदय, भवती इदानीं करोति वा, नो चेत् किञ्चित् समयानन्तरं वा? अस्तु, विभूति महोदय, भवान् करोतु। कूपी ददाति उमेशः। उमेशः कूपी कूपी रूपं न जानामि। नदी शब्दवत्, द्वितीया विभक्ति एकवचनं किं भवति? नदी। कूपी कूपीं ददाति दापयति। सम्यक्। सम्पूर्णवाक्यम्। उमेशः कूपीं दापयति। कूपीम् अत्र अनुस्वारः न दृश्यते, कूपीं तत्र। रुकु महोदय। भोजनं करोति
मातुलः मातुलः भोजनं कारयति सुबलक्ष्मी महोदय नमस्कारः महोदय। नमस्कार महोदय। दर्शकाः हसन्ति। विदूषकः विदूषकः दर्शकान् हासयन्ति। विदूषकः हासयति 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 सम्यक्। विभूति महोदय। स्यूतः क्रीणाति स्नुषा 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 अर्थ किम्? स्नुषा इत्युक्ते डाटर् इन् लॉ। ओ डाटर् इन् लॉ। डाटर् इन् लॉ। स्नुषा स्यू स्यू स्यूतान् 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 क्रीणयति विशेषपदं क्री धातुः आदौ क्रा इति भवति। दा धातु क्रोणयति न न न भवान् उक्तवान् किल तत्र ददाति इत्युक्ते तस्य निजन्तरूपं किम्? दापयति। तादृशमेव। क्री क्रा इति आदौ भवति, अतः आकारान्त धातुः इव एव तस्य रूपमपि भवति। दा दापयति। क्रा प्रापयति। सम्पूर्णवाक्यं वदतु। स्नुषा स्यूतान् क्रापयति। स्नुषा स्यूतं क्रापयति। महोदय। The daughter-in-law is buying the bag. Made somebody to buy the bag. Okay. ननान्दा वस्तूनि आनयति आनयति तद् नयति इत्यस्य रूपं किम् इति आदौ चिन्तयतु, तदनन्तरम् आयोजयतु। Okay, आनयति just the reverse of that. So परन्तु ननान्दा वस्तूनि नययति न स्मरामि महोदय। I have to review that. It's okay. अत्र नी धातुः किल, अन्ते ईकारान्तः ईकारान्तः अस्ति चेत् तत्र आय् स्थापयतु। अतः नकारः योगः आय्, योगः अयति। आनाययति। नयति इत्युक्ते नाययति, आनयति आनाययति। सम्पूर्णवाक्यं। सो ननान्दा वस्तूनि आनानयति। सुबु महोदय। कुम्भकर्णः उत्तिष्ठति। सैनिकाः अस्ति। सैनिकाः कुम्भकर्णं सैनिकाः उत्थापयन्ति। सैनिकाः कुम्भकर्णम् उत्थापयन्ति। सम्यक् सम्यक्। विभूति महोदय। पेटिका पेटिका नुदति सेवकः। सेवकः पेटिका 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 द्वितीया विभक्ति एकवचनं। लता शब्दवत्, सीता शब्दवत्।
तत्र सीता द्वितीया विभक्ति किं भवति एकवचनं केवलं मकारं योजयतु तावदेव सीता सीतां तादृशं पेटिका पेटिकां हम्म नुदति नोदयति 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 नुद् गुणकार्यं धातुः नुद् धातुः नु नो इति भवति अतः नोदयति नुद् नो सेवकः पेटिकां नोदयति सम्यक् सेवकः पेटिकां नोदयति अस्तु किमपि संशयः अस्ति वा संशयः अस्ति चेत् पृच्छन्तु अस्तु अद्य वयं नूतनविषयं जानीमः प्रयोजककर्ता प्रयोज्यकर्ता तत्र उदाहरणम् अध्यापकः छात्रेण पत्रं लेखयति अध्यापकः तत्र कर्ता द्वयमस्ति अध्यापकः अपि एकः कर्ता छात्रेण अपि एकः कर्ता अध्यापकः प्रयोजककर्ता छात्रेण प्रयोज्यकर्ता द्वयमपि कर्तृपदमेव निजन्तवाक्येषु सामान्यनियमः किम् इत्युक्ते कर्तरिप्रयोगे भवति वाक्यानि कर्तरिप्रयोगे भवति सामान्यतया अतः केवलं कर्तरिप्रयोगस्य विषये वयं ज्ञास्यामः तत्र कर्मणि प्रयोगः अपि अस्ति किन्तु केवलं वयं कर्तरिप्रयोगस्य विषये ज्ञास्यामः प्रयोजककर्ता कः प्रयोजककर्ता इत्युक्ते प्रेरककर्तुः यः प्रेरयति सः प्रयोजककर्ता अत्र प्रयोजककर्ता अध्यापकः अध्यापकः एव प्रेरयति किं करोति अध्यापकः छात्रं प्रेरयति पत्रं लिखतु इति सः एव प्रेरयति अतः अध्यापकः एव प्रयोजककर्ता सर्वदा प्रथमाविभक्त्यामेव भवति प्रयोजककर्ता प्रयोज्यकर्ता इत्युक्ते प्रेरितकर्तुः यः प्रेरितः भवति सः प्रयोज्यकर्ता अत्र छात्रः एव प्रयोज्यकर्ता अध्यापकः प्रेरयति लिखतु इति प्रेरयति किन्तु वस्तुतः कः यः लिखति सः एव प्रयोज्यकर्ता कार्यं वस्तुतः प्रयोज्यकर्ता एव करोति प्रयोजककर्ता केवलं प्रेरयति प्रयोज्यकर्ता एव कार्यं करोति अत्र अध्यापकः छात्रं पत्रं लिखतु इति प्रेरयति अतः अध्यापकः प्रयोजककर्ता छात्रः एव लिखति लेखनकार्यं छात्रः एव करोति अतः सः एव प्रयोज्यकर्ता प्रयोज्यकर्ता तृतीया विभक्त्यां भवति अतः कर्ता सर्वदा कर्ता प्रथमा विभक्त्यामेव भवति वयम् इदानीमेव दृष्टवन्तः किल तत्र प्रथम स्लैड् मध्ये किम् आसीत् तत्र क्षम्यताम् एकनिमिषम् तत्र प्रकोष्ठः मार्जयति कर्मकारः कर्मकारः प्रकोष्ठं मार्जयति तत्र कर्मकारः प्रेरयति सः एव प्रेरयति तत्र सः एव प्रयोजककर्ता एतस्मिन् वाक्ये प्रयोज्यकर्ता एव नास्ति केवलं प्रयोजककर्ता एव अस्ति सो कर्मकारः प्रकोष्ठं मार्जयति इत्युक्ते तत्र सः प्रेरयति प्रकोष्ठं मार्जयतु किन्तु कं प्रेरयति इति विषयः तत्र नास्ति केवलं प्रयोजककर्ता एव अस्ति तत्र प्रयोज्यकर्ता एतस्मिन् वाक्ये नास्ति सर्वेषु वाक्येषु अपि तादृशमेव अत्र श्लोकः
स्मरति शिक्षिका शिक्षिका श्लोकं स्मारयति शिक्षिका स्मारयति कं स्मारयति इति तत्र नास्ति तत्र केवलं प्रेरकः कः तस्मिन् विषये एव तत्र अस्ति प्रयोजककर्ता एव तत्र अस्ति प्रयोज्यकर्ता एतस्मिन् वाक्ये नास्ति इदानीं वयं प्रयोज्यकर्ता इति अपि एकमपि विषयमपि वयं जानीमः अतः तत्र अध्यापकः अपि अस्ति छात्रः अपि अस्ति किन्तु अध्यापकः प्रयोजककर्ता छात्रः प्रयोज्यकर्ता अतः प्रयोजककर्ता अध्यापकः प्रथमा विभक्त्याम् अस्ति प्रयोज्यकर्ता तृतीया विभक्त्याम् अस्ति तत्र क्रियापदं प्रयोजककर्ताम् एव अनुसरति अतः अध्यापकः इति एकवचने अस्ति अतः तत्र क्रियापदमपि एकवचने अस्ति तत्र अध्यापकाः इति अस्ति चेत् तत्र लेखयन्ति इति भवति किल तादृशं लेखयन्ति अध्यापकः इति अस्ति इति कारणेन लेखयति तत्र बहुवचने अस्ति चेत् क्रियापदमपि बहुवचने एव भवति अध्यापकाः इत्युक्ते तत्र लेखयन्ति इति भवति अतः सर्वदा क्रियापदं प्रयोजककर्तारम् एव अनुसरति प्रयोज्यकर्ता विषये किमपि चिन्ता मास्तु केवलं स्मरन्तु प्रयोज्यकर्ता तृतीया विभक्त्यां भवति इति तत्र प्रयोजककर्ता प्रथमा विभक्ति प्रयोज्यकर्ता तृतीया विभक्ति सर्वदा क्रियापदं प्रयोजककर्तारम् एव अनुसरति त्रयः विषयाः तत्र सन्ति अतः प्रेरककर्ता प्रयोजककर्ता प्रथमा विभक्त्यां भवति प्रयोज्यकर्ता प्रेरितकर्ता तृतीया विभक्त्यां भवति क्रियापदं प्रयोजककर्तारम् अनुसरति उदाहरणं पश्यामः जनकः सेवकेन तण्डुलं पाचयति अत्र जनकः कः प्रयोजककर्ता वा प्रयोज्यकर्ता वा प्रयोजककर्ता सेवकेन प्रयोज्यकर्ता क्रियापदं किम् अनुसरति प्रयोजककर्तारम् अनुसरति वा जनकः पाचयति जनकः सेवकेन पाचयति त्वं मया तण्डुलं पाचयसि तत्र त्वम् इति अस्ति सर्वदा क्रियापदं प्रयोजककर्तारमेव अनुसरति अतः पाचयसि तस्य अर्थः कः विभूति महोदय भवान् वदति वा त्वं प्रयोजककर्ता पाचयसि क्रियापद प्रयोजककर्ता it will follow क्रियापद will follow प्रयोजककर्ता क्रियापदं प्रयोजककर्तारम् अनुसरति मया तत्र मया तृतीया विभक्ति अस्तु by me त्वं मया तण्डुलं पाचयसि you are making me to cook the rice right अतः त्वं so you are only making me do it अतः त्वम् इति प्रयोजककर्ता तत्र तण्डुलं कः पाचयसि कः पाचयति मया मया इत्युक्ते अहमेव पाचयामि अतः तत्र मया इति तृतीया विभक्त्याम् अस्ति तण्डुलं तत्र किमपि परिवर्तनं नास्ति कर्मपदं तावदेव पाचयसि इति क्रियापदं त्वम् इति प्रयोजककर्ता यू आर् द वन् मेकिङ्ग् मी टु कुक् अतः त्वम् इति अस्ति इति कारणेन पाचयसि प्रयोजककर्तारम् अनुसरति क्रियापदम् रुक्कु महोदये भवती वदति वा अस्तु महोदय अहं
त्वया तण्डुलं पाचयामि. सो प्रयोजककर्ता अहम् इति पाचयामि इति क्रियापदं प्रयोजककर्तारम् अहम् अनुसरति. सो पाचयामि उत्तमपुरुषे एकवचने अस्ति. त्वया इति प्रयोज्यकर्ता तृतीया विभक्तौ अस्ति. अर्थः कः? त्वं नो अहं I'm making you cook the rice. So reverse of the previous one. I am making you to cook the rice. भवान् एव पाचककार्यं करोति, अहं प्रेरयामि. अतः अहमेव प्रेरककर्तुः, प्रयोजककर्ता. अतः प्रयोजककर्ता सर्वदा प्रथमा विभक्त्यां भवति. अतः अहम् इति अस्ति. त्वया त्वं तस्य तृतीया विभक्ति एकवचनं त्वया. तदनन्तरं तण्डुलम् इति कर्मपदं. पाचयामि कर्तारं प्रयोजककर्तारम् अनुसरति. अहम् इति अस्ति, अतः पाचयामि. तत्र त्वम्, अतः पाचयसि. तत्र जनकः, अतः पाचयति. सुबु महोदय, भवती पठति वा? महोदय, छात्रः उत्तरं लिखति. अध्यापिका छात्रेण उत्तरं लेखयति. तत्र अध्यापिका इति प्रयोजककर्ता, अध्यापिका क्रियापदं लेखयति इति क्रियापदम् अनुसरति. एकवचने एव अस्ति अध्यापिका, अतः लेखयति अपि एकवचने. छात्रेण इति प्रयोज्यकर्ता, प्रेरितः इति, अतः तृतीया विभक्तौ अस्ति. कर्मपदम् उत्तरम् अस्ति. टीचर इज मेकिंग टू राइट आंसर बाय स्टूडेंट. धन्यवादः. धन्यवादः महोदय. विभूति महोदय, वदतु महोदय. क्षम्यतां, न, तत्र अध्यापिकाः बहुवचने अस्ति इति अहम् अस्तु, क्षम्यताम्. चिन्ता मास्तु. विभूति महोदय. अध्यापिकाः छात्रेण उत्तरं लेखयन्ति. अध्यापिकाः बहुवचन प्रयोजककर्ता. लेखयन्ति क्रियापदं प्रयोजककर्ता अनुसरन्ति. छात्रेण इति प्रयोज्यकर्ता तृतीया विभक्ति एकवचन. उत्तरं कर्मपद. So the teachers are making the students write the answer. Only one student, अतः छात्रेण. The teachers are making student. सम्यक्, धन्यवादः. रुकु महोदय. छात्राः उत्तरं लिखन्ति. अध्यापिका छात्राभिः उत्तरं लेखयति. अध्यापिका इति प्रयोजककर्ता, लेखयति क्रियापदं प्रथमपुरुषे एकवचने अध्यापिका इति प्रयोजककर्तारम् अनुसरति. छात्राभिः बहुवचने तृतीया विभक्तौ अस्ति. द प्रयोज्यकर्ता. अर्थः कः? अतः द टीचर्स मेकिंग द स्टूडेंट्स राइट द आंसर. द टीचर, ओनली वन टीचर. एका एव अध्यापिका अस्ति. सा किं करोति? छात्रान् उत्तरं लिखतु इति प्रेरयति. उत्तरं लिखन्तु इति प्रेरयति. सुबु महोदय. त्वं छात्राभिः उत्तरं लेखयसि. अत्र त्वम् इति प्रयोजककर्ता.
छात्राभिः इति प्रयोज्यकर्ता प्रेरितः त्वम् इति प्रयोजककर्ता क्रियापदम् अनुसरति अतः लेखयसि मध्यमपुरुषे एकवचने अस्ति you are making students to write the answer. सम्यक् धन्यवादः चैत्रा महोदये भवती प्रयत्नं करोति वा नो चेत् अनन्तरं वा विभूति महोदय अहं छात्राभिः उत्तरं लेखयामि अत्र अहं प्रयोजककर्ता अस्ति लेखयामि उत्तमपुरुष एकवचनं लेखयामि क्रियापद प्रयोजककर्ता अहम् अनुसरति छात्राभिः by the students बहुवचन उत्तरम कर्मपद so I am making the students write the answers. सम्यक् धन्यवादः इदानीं किञ्चित् अभ्यासं कुर्मः क्षम्यतां रुक्मिणी महोदय बालकः तण्डुलं पचति सो माता बालकेन तण्डुलं पाचयति तदेव माता प्रयोजककर्ता बालकेन इति प्रयोज्य बालकः प्रयोज्यकर्ता पाचयति इति प्रयोजककर्तारम् अनुसरति पाचयति प्रथमपुरुषे एकवचने भवति सम्यक् धन्यवादः सुबु महोदय अर्चकः पूजां करोति पिता अर्चकेन पूजां कारयति पिता प्रयोजककर्ता अस्ति अतः करोति इति क्रियापदमपि एकवचने कारयति इति अस्ति अर्चकेन इति प्रेरितः प्रयोज्यकर्ता तृतीयविभक्तौ अस्ति कर्मपदपरिवर्तनं न भवति सम्यक् धन्यवादः चैत्रा महोदय भवती कर्तुम् इच्छति वा विभूति महोदय पुत्रः वस्त्राणि प्रक्षालयति रजकः पुत्रेण वस्त्राणि प्रक्षालयति यथा मार्जयति तादृशमेव निजन्ते एव अस्ति अतः तत्र रूपं समानं भवति स्वार्थे निच् प्रेरणार्थे निच् मार्जयति अपि प्रेरणार्थे स्वार्थे द्वयमपि रूपं समानं तादृशमेव तत्रापि प्रक्षालयति सेम् प्रक्षालयति सेम् सो रजकः पुत्रेण वस्त्राणि प्रक्षालयति रजकः प्रयोजककर्ता पुत्र प्रयोज्यकर्ता वस्त्राणि कर्मपद प्रक्षालयति क्रियापद रजकः प्रयोजककर्ता रजकः अनुसरति प्रयोजककर्तारम् अनुसरति क्रियापदम् अनुसरति धन्यवादः
ऋकुमहोदय अनुजा वस्तूनि सङ्गृह्णाति माला माला अनुजया वस्तूनि ग्रह धातुः अस्ति already given सङ्ग्राहयति सम्यक् so सङ्ग्राहयति प्रयोज्यकर्तारं माला इति पदम् अनुसरति प्रथमपुरुषे एकवचने सम्यक् सुब्बलक्ष्मी महोदय युवकः फलानि चिनोति वृद्धः अस्ति वृद्धः युवकेन फलानि चाययति सम्यक् वृद्धः इति प्रयोजककर्ता युवकेन इति प्रयोज्यकर्ता अस्ति चिनोति धातुः चाययति इति निजन्ते भवति तत्र वृद्धः प्रयोजककर्ता अतः तम् अनुसरति सम्यक् धन्यवादः धन्यवादः विभूति महोदय तक्षकः विग्रहं निर्माति अग्रजः अग्रजः तक्षकेन विग्रहं निर्मयति अन्ते आयति इति श्रवणीयं तत्र अन्ते आयति इति भवति निजन्ते अतः किं भवति निर्मयति मा इति धातुः मा इति आकारान्त धातुः दा यथा दा किं भवति दा दापयति मा मापयति इदानीम् उपसर्गमपि योजयतु निर्मापयति सम्यक् सम्पूर्णवाक्यम् अग्रजः तक्षकेन विग्रहं निर्मापयति अत्र अग्रजः प्रयोजककर्ता तक्षकेन प्रयोज्यकर्ता निर्मापयति क्रियापद इति अग्रजः अनुसरति विग्रहं कर्मपद so agraja means elder brother the elder brother is making the takshaka means silpi carpenter making the idols vigraha idols so agre means forward, right? So agrajah, who is before you, who is so far tasmin ate anu ityukte somebody who follows atah eva anujah agrajah anujah anujah thank you मम अवसरः भगिनी आं महोदय सेवकः भारं वहति गृहिणी सेवकेन भारं वाहयति सम्यक् भारं वाहयति प्रयोजककर्ता वदतु प्रयोजककर्ता गृहिणी प्रयोज्यकर्ता सेवकः तस्मात् तृतीया विभक्तौ सेवकेन इत्यस्ति वाहयति इति क्रियापदं गृहिणी इति प्रयोजककर्तारम् अनुसरति प्रथमा विभक्तौ एकवचने
धन्यवादः। अस्तु, इदानीं वयं दृष्टवन्तः तत्र प्रयोज्यकर्ता सर्वेषु वाक्येषु तृतीया विभक्त्याम् अस्ति, किन्तु कस्मिंश्चित् समये प्रयोज्यकर्ता द्वितीया विभक्त्यामपि भवति। सामान्यतया तृतीया विभक्त्यामेव भवति प्रयोज्यकर्ता, किन्तु कस्मिंश्चित् समये द्वितीया विभक्त्यामपि भवति। कुत्र कुत्र द्वितीया विभक्त्यां भवति इति पश्यामः। अध्यापकः छात्रं पाठं पाठयति। तत्र अध्यापकः प्रयोजककर्ता, प्रयोज्यकर्ता छात्रः। तत्र छात्रेण इति तृतीया विभक्त्यां नास्ति, द्वितीया विभक्त्याम् अस्ति, किन्तु तत्र पश्यतु अध्यापकः छात्रेण पत्रं लेखयति। तत्र छात्रः प्रयोज्यकर्ता तृतीया विभक्त्याम् अस्ति। किमर्थं तत्र द्वितीया, किमर्थं तत्र तृतीया? अत्र नियमः अस्ति, सूत्रम् अस्ति, कुत्र द्वितीयायां भवति इति सूत्रम् अस्ति। क्रियापदानाम् अर्थं दृष्ट्वा द्वितीया तृतीया वा करणीया भवति। विशिष्टपञ्चधातूनां निजन्ते प्रयोज्यकर्तुः द्वितीयायां भवति। गत्यर्थकधातवः सन्ति चेत् तत्र द्वितीयायां भवति। गत्यर्थकः इत्युक्ते मूव्मेंट, ऑल काइंड्स ऑफ मूव्मेंट। गच्छति, आगच्छति, याति, प्राप्नोति, रीच्ड, अराइव्ड इति अर्थः। संचरति, वांडरिंग। अटति, तदपि वांडरिंग, स्ट्रोलिंग। अनुसरति, फॉलोइंग। ये सर्वे अपि गत्यर्थक क्रियापदानि। किमपि क्रियापदम् अत्र वाक्ये अस्ति चेत् तत्र प्रयोज्यकर्ता द्वितीयायां भवति। बुद्ध्यर्थकधातवः जानाति, बुध्यते, अवगच्छति, वेति। एतेषु किमपि क्रियापदं वाक्ये अस्ति चेत् तत्रापि प्रयोज्यकर्ता द्वितीयायां भवति। भोजनार्थकधातवः भुङ्क्ते, पिबति, अश्नाति, घसति। ये सर्वे अपि भोजनार्थकधातवः क्रियापदानि। तेषु अपि किमपि एकं क्रियापदं वाक्ये दृश्यते चेत् तत्रापि प्रयोज्यकर्ता द्वितीयायां भवति। शब्दकर्मकधातवः यत्र कर्मपदं शब्दः अथवा ध्वनिः भवति। उदाहरणार्थं कर्मपदम् अत्र ग्रन्थः, वेदः, श्लोकः, गीतं, काव्यं, वार्ता, गद्यं, पद्यम्। एतेषु किमपि पदम् अत्र कर्मपदं भवति चेत् क्रियापदमपि किमपि पठति, नो चेत् शृणोति, नो चेत् अधीते इति अस्ति चेत् तत्रापि द्वितीयायां भवति प्रयोज्यकर्ता। अतः केवलं तत्र धातवः के इति जानन्तु। केवलं त्रयः क्रियापदानि एव, पठति, शृणोति, अधीते। एतेषु किमपि एकं क्रियापदम् अत्र वाक्ये अस्ति चेत् तत्रापि प्रयोज्यकर्ता द्वितीयायां भवति। अकर्मकधातवः हसति, रोदिति, उपविशति, तिष्ठति। एतादृशं किमपि अकर्मकक्रियापदम् अस्ति चेदपि तत्र प्रयोज्यकर्ता द्वितीयायां भवति। अतः केवलं जानन्तु क्रियापदानि के सन्ति इति। गत्यर्थकधातुः वा बुद्ध्यर्थकधातुः वा केवलं ज्ञानार्थं तत्र अहं दर्शयामि।
किन्तु तत्र मुख्यः विषयः किम् इत्युक्ते क्रियापदं के क्रियापदानि सन्ति इति जानन्तु क्रियापदं ज्ञात्वा एव वयं निर्णयं कर्तुं शक्नुमः अत्र प्रयोज्यकर्ता द्वितीयायां भवति वा तृतीयायां भवति वा इति। अतः क्रियापदानि ज्ञानम् एव आवश्यकं तत्र। गच्छति आगच्छति एतादृशं तत्र अधीते पर्यन्तम् 18 क्रियापदानि सन्ति, इतोपि अधिकाः सन्ति, किन्तु मुख्यः क्रियापदानि इत्युक्ते एते सर्वे एव। अतः क्रियापदानि जानन्तु, तत्र गच्छति आगच्छति तादृशं जानाति, बुध्यते, अवगच्छति, पिबति, अश्नाति, घसति, ये सर्वे किमपि क्रियापदं वाक्ये दृश्यते चेत् तत्र प्रयोज्यकर्ता द्वितीयायां भवति। अभ्यासं कुर्मः, चिन्ता मास्तु। किन्तु तत्र अपवादः अपि अस्ति। तत्र वयं दृष्टवन्तः गत्यर्थकधातुः सर्वे अपि धातवः सर्वे अपि द्वितीयायां भवति इति। किन्तु नयति, आनयति, वहति एते अपि क्रियापदानि सर्वे अपि गत्यर्थक एव, किन्तु ते सर्वे तृतीयायां भवति, न तु द्वितीया। सो सामान्यतया प्रयोज्यकर्ता तृतीयायामेव भवति। तत्र एकः अपवादः आसीत्, के क्रियापदानि द्वितीयायां भवति इति। तत्र इतोपि एकः अपवादः अपि तत्र भवति। तत्र The circular argument, महोदय। अतः वयं किं कुर्मः, तत्र के क्रियापदानि तृतीयायाम् अस्ति योजयन्तु। सामान्य क्रियापदानि सर्वे अपि तृतीयायामेव तत्र प्रयोज्यकर्ता, तत्र यथा पाचयति, लेखयति, तत्र प्रयोज्यकर्ता तृतीयायामेव भवति। तत्र नयति अपि योजयतु, नाययति, आनाययति अपि योजयतु, वाहयति अपि योजयतु, ये सर्वे तृतीयायां तत्र प्रयोज्यकर्ता भवति, क्षम्यताम्। तादृशं भोजनार्थकविषये अत्ति, खादति, भक्षयति इति अस्ति चेत् तत्रापि प्रयोज्यकर्ता तृतीयायामेव भवति। वयं सामान्यतया खादति इत्येव उपयोगं कुर्मः, अत्ति, आदयति इति वयं न उपयोगं कुर्मः, सर्वदा खादयति इत्येव भवति। सामान्यतया प्रयोगे खादयति इत्येव अस्ति, तत्र तृतीयायां भवति प्रयोज्यकर्ता। भक्षयति अपि तृतीयायां भवति, किन्तु तत्रापि एकः विषयः अस्ति, अनन्तरं पश्यामः, हिंसा इति। इदानीं जानन्तु, भक्षयति पितामही भटुना मोदकं भक्षयति। भटुः इत्युक्ते बालकः, पितामही भटुना मोदकं भक्षयति। अत्र भक्षयति इति अस्ति इति कारणेन तत्र प्रयोजकर्ता तृतीयायामेव भवति। अतः ये सर्वे अपि तृतीयायां भवति इति स्मरन्तु। पश्यति, जल्पति इति अस्ति चेत् द्वितीयायां भवति, तत्र प्रयोज्यकर्ता द्वितीयाविभक्त्यामेव भवति। अतः एतद् द्वयमपि तत्र योजयतु, यथा गत्यर्थकधातवः, भोजनार्थकधातवः, तत्र पश्यति, जल्पति तदपि तत्र योजयतु, द्वितीयायां भवति इति कारणेन। वयम् अभ्यासं कुर्मः, चिन्ता मास्तु। प्रथमवारं भ्रमः एव भवति, किन्तु वयम् अभ्यासं कुर्मः, तदनन्तरं स्पष्टं भवति। अतः मुख्यविषयः एतदेव। तत्र एते सर्वे अपि क्रियापदानि तृतीयायां भवति। सामान्यतया प्रयोजककर्ता तृतीयायामेव भवति, यथा लेखयति, पाचयति, दापयति, सर्वे क्रियापदानि तत्र प्रयोजकर्ता किं तृतीयायामेव भवति। तत्र एतदपि योजयतु, वाहयति, भक्षयति, नाययति, आनाययति, आदयति, खादयति, स्मारयति, ग्रापयति, ये सर्वे अपि तृतीयायां भवति। अत्र द्वितीयायां ये सर्वे भवन्ति इति।
एकवारं द्विवारं वयम् अभ्यासं कुर्मः इदानीं जस्ट् तत्र कुत्र तृतीया कुत्र द्वितीया इति किञ्चित् जानन्तु सर्वे क्रियापदानि सर्वाणि अपि एकं वारमेव वयं न स्मर्तुं शक्नुमः किञ्चित् अभ्यासं कृत्वा कृत्वा आगच्छति चिन्ता मास्तु सूत्रमपि अस्ति तत्र एतेन सूत्रेण एव एतत् सूत्रमेव सूचयति कुत्र द्वितीया विभक्ति भवति प्रयोज्यकर्ता कुत्र कुत्र द्वितीयायां भवति इति गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकानाम् अनि कर्ता सह अतः तत्र किं वदति इत्युक्ते ये सर्वे अपि धातवः एतादृशं गति धातवः सन्ति चेत् बुद्धि धातवः सन्ति चेत् तत्र सर्वत्र प्रयोज्यकर्ता केवलं द्वितीयायामेव भवति न तु तृतीया इत्येव तस्य अर्थः अस्तु इदानीं महोदय तत्र सूत्रे आणि अपि च लुप्तविभक्तिकम् अत्र णौ सप्तमी एकवचनं प्रथमा एकवचनं विषयाः सन्ति वयं अस्मिन् स्तरे न जानीमः वा इदानीं मास्तु महोदय अत्र सूत्रे विभक्तिरूपाणि भवति एव विभक्तिरूपं तत्र का विभक्ति अस्ति इति ज्ञात्वा वयम् अवगन्तुं शक्नुमः तत्र आदेशः कः आगमः कः एतादृशम् अत्र अतः इदानीं मास्तु किन्तु भवती ज्ञातुम् इच्छति चेत् अहम् एकं लिङ्क् प्रेषयिष्यामि सिग्नल् मध्ये भवती पश्यतु अत्र सूत्रे धन्यवादः उत्तरं when you're writing some essays that information is useful. धन्यवादः महोदय. But when we are learning the sutra, if we know in which vibhakti each word in that sutram is there, it will be easy only for us to understand, particularly for the sandhi. Tatra iko yanachi iti asti chet tatra ikah iti asti yan iti asti tatra iko iti sasti vibhaktiyam asti. So always the adesha varnaha will be in prathama vibhakti. So tatra yan ityeva adesha varnaha. So it will be in prathama vibhakti. So you can, for sandhi reason, if you know the sutram, it will be very, very helpful. If you know the sutram, you can easily say what is the adesha varnaha tatra, kasmin sthane ete varnaha adeshah bhavanti, etat sarvam vayam uttamataya jnatum shaknumah. So for, at least for sandhi, you should know what is the vibhakti used in each sutra. So रटनं कर्तुम् इच्छन्ति चेत् एतत् सूत्रमपि रटनं कुर्वन्तु. So आदौ गत्यर्थकधातवः तस्मिन् विषये अभ्यासं कुर्मः. इदानीं कस्याः अवसरः? लास्ट् टैम् भवत्याः अवसरः वा? अस्तु वदति वा? तत्र गच्छति इति गत्यर्थकधातुः, अतः रामम् इति भवति. प्रयोजककर्ता कैकेयी रामं वनं गमयति. रामम् इति प्रयोज्यकर्ता अस्ति. कैकेयी इति अनुसरति क्रियापदं गमयति इति.
अतः तत्र वाक्ये गत्यर्थक धातुः गम् धातुः अस्ति, क्रियापदं गच्छति इति अस्ति, अतः एव प्रयोज्यकर्ता द्वितीयायां भवति। धन्यवादः महोदय। धन्यवादः। विभूति महोदय। भरतः अयोध्याम् आगच्छति। कैकेयी कैकेयी प्रयोजककर्ता, भरतः प्रयोज्यकर्ता, आगच्छति गत्यर्थक धातु, कैकेयी भरतम् अयोध्याम् आगमिष्यति। आगमयति आगमयति। सम्यक्, धन्यवादः। धन्यवादः। भवान् वक्तुम् इच्छति वा प्रयोजककर्ता प्रयोज्यकर्ता क्रियापदं किम् अनुसरति इति? आगमयति क्रियापदं कैकेयी अनुसरति प्रयोजककर्ता। भरतं द्वितीया विभक्ति गत्यर्थक धातु। सम्यक्। अतः गच्छति आगच्छति इति अस्ति चेत् तत्र तस्य निजन्तरूपं गमयति आगमयति इति भवति। एते क्रियापदं किमपि तत्र अस्ति चेत् गत्यर्थक क्रियापदं किमपि अस्ति चेत् तत्र प्रयोज्यकर्ता सर्वदा द्वितीयायामेव भवति। सम्यक् महोदय, धन्यवादः। रुकु महोदय। महोदय, एकः प्रश्नः। सो निजन्त धातवानां निजन्तरूपे द्विकर्मकः इति नास्ति किल? तत्र द्विकर्मक इति दृश्यते, परन्तु भेदः इति द्विकर्मक धातु इति निजन्तरूपाणां नास्ति। न तादृशं नास्ति, निजन्तरूपाणामपि अस्ति एव। अस्ति एव? Oh, okay. So that is this what that is? Like a dvikarmaka rupam? Not all the dvikarmaka dhatus comes under this category. अत्र गत्यर्थक धातुः तादृशं तत्र किमर्थं चेत् तत्र वहति इति अस्ति किल? वहति द्विकर्मक धातुः एव। तस्य प्रयोगः तत्र वयं द्रष्टुं शक्नुमः। गत्यर्थक धातौ तृतीयायामपि द्वितीयायामपि भवति इति न वक्तुं क्षम्यताम्। actually doesn't happen that way महोदय। No, वहति इति अर्थ भिन्नार्थः भवति। वहति चेत् नदी वहति इत्युक्ते तत् something else, carrying in that meaning, it's a different meaning, right? So अत्र न अहं तादृशं चिन्तितवती। वहति इति फ्लोयिङ्ग् इति अर्थे भवति चेत् तत्र अकर्मक भवति। That's what I'm saying. Yeah, okay. अकर्मक अस्तु। किन्तु यदा सकर्मक इति भवति तत्र द्विकर्मक धातौ द्वितीयायां भवति। तत्र सकर्मक धातु अस्ति चेत् कर्मपदम् अस्ति इति एव अर्थः। किन्तु तत्र निजन्ते तृतीयायामेव भवति। वाहति इति क्रियापदं वाहयति इति वयं पूर्वमेव दृष्टवन्तः किल? अत्र सेवकेन भारं वाहयति इति एव तत्र अस्ति। अत्र द्विकर्मक नास्ति। अत्र पश्यतु, तत्र गृहिणी भारं सेवकेन वाहयति इति एव अस्ति। सेवकं भारं वाहयति इति नास्ति। अतः तत्र द्वितीयायां न भवति। यथा द्विकर्मक धातौ तत्र तृतीयायामेव अस्ति किल? द्विकर्मक ऐ डोंट थिंक अत्र निजन्ते तादृशं न अप्लिकेशन् भवति। न ओके
that was my prashna. Then ekopi prashnah. So pra upasarga asti chet nijantarupam asti va? किम् एकवारं वदतु. No, see, vah dhatoh pra upasargah asti chet रूपं किम्? प्रवाहयति. प्रवाहयति. ओके. सो कः अर्थः तत्र? प्रयोजनं उदाहरणं दातुं शक्नोति वा? प्रवाहयति. अगस्त्यमुनिः कावेरी नदीं प्रवाहयति. ओ उत्तमम् उत्तमम् उत्तमम्. अस्तु अस्तु, अवगतम् अद्य अवगतम्. So this climate change, like that's can you say pravahayati tatra? I don't know what you would say for climate change, but parantu वातावरणस्य परिवर्तनं, climate change. So bhavati किं वक्तुम् इच्छति? No, I was just thinking pravahayati prayojanani. I mean vakye kam ईदृशं रूपं अस्ति इति चिन्तयामि. चिन्ता मास्तु, ऐ विल् थिङ्क् अबौट् इट्. प्रश्नान् अस्ति चेत् सन्ति चेत् अहं त्वां सिग्नल् मध्ये प्रेषयतु. सिग्नल् मध्ये सन्देशं प्रेषयतु. वयं चर्चां कुर्मः. धन्यवादः. क्षम्यतां फॉर डिस्ट्राक्शन. I mean न चिन्ता किमपि संशयः तत्र in the previous sentence तत्र द्वे कर्मपदौ स्तः. सत्यं. That's why I had that doubt in my mind. अहमपि तादृशम् एकवारं चिन्तितवती. किमपि तत्र 16 धातवः सन्ति द्विकर्मक धातुषु, किन्तु तेषां प्रयोगः तत्र केवलं वह् धातु इत्येव तत्र भवति. तत्र 16 धातवः सन्ति चेदपि तेषु वह् धातुः केवलं वह् धातुः एव, किन्तु तदपि तत्र तृतीयायामेव भवति, न तु तत्र प्रयोजकर्ता द्वितीयायां न भवति. अतः द्विकर्मक इत्यस्य विषयः तत्र न प्रयोगम् अस्ति इत्येव चिन्तयामि. केवलं तेषु धातुषु द्विकर्मक धातु, those set of dhatus can't be applied here. That's what I'm trying to say. Yeah. I that was my initial question, whether the nijanta dhatu roop, that roopam, does it have that concept? No. My kopi prashna, but now nasmarami. अस्तु, अनन्तरं पृच्छतु. नो चेत् सन्देशं प्रेषयतु. हनुमान् मम अवसरः इति अहं चिन्तयामि. भवत्याः अवसरः एव. अस्तु, वदतु. हनुमान् लङ्कां याति. रामः हनुमन्तं लङ्कां यापयति. या धातुः आकारान्त धातुः. साधु वा? सम्यक्, धन्यवादः. एकोपि प्रश्नः महोदय. निजन्त धातु रूपाणि औपदेशिकदातवः न औपदेशिक, न आतिदेशिक. आतिदेशिक. यथा सन्नन्तदातवः नूतनदातवः, तादृशं निजन्तदातवः अपि नूतन दातवः, अतः आतिदेशिकदातवः.
ओके अस्तु अस्तु धन्यवादः महोदय धन्यवादः। सुब्बलक्ष्मी महोदय। महोदय, रामः लङ्कां प्राप्नोति, वानरसेना अस्ति। प्राप्नोति इति प्राप्नोति इत्युक्ते रीच्ड् रीच्ड्, तत्र गत्यर्थकः इति एव। वानरसेना रामं लङ्कां प्रापयति। तत्र वानरसेना प्रयोजककर्ता क्षम्यतां प्रापयति इति क्रियापदम् अनुसरति। रामम् इति द्वितीया विभक्तौ अस्ति, प्रापयति इति धातुः कारणेन लङ्कां कर्मपदं तदेव भवति। सम्यक्, धन्यवादः। विभूति महोदय। वने वानराः सञ्चरन्ति। सुग्रीवः सुग्रीवः वनं वानराः सञ्चारयन्ति। सञ्चारयन्ति, सम्यक्। किन्तु तत्र वने एव भवति, वानराः एव परिवर्तनं तत्र करणीयम्। अतः किं भवति? वानराः द्वितीया बहुवचनं किम्? वानरः रामपद रामान् वानरान्। सुग्रीवः वनं वानरान् सञ्चरयन्ति। सुग्रीवः वने वानरान् सञ्चारयन्ति। तत्र वने वने एव। ओके, वने वने प्रयोज्यकर्ता तत्र वानराः, अतः तस्य परिवर्तनमेव भवति। रैट्, सम्यक्। क्रियापदस्य परिवर्तनमपि भवति तत्र। क्रियापदस्य किं महोदय, क्षम्यताम्। नो तत्र सञ्चरन्ति इति क्रियापदस्य परिवर्तनमपि भवति निजन्तरूपे प्रथमा विभक्ति एकवचनरूपं। तत्र एकवचने भवति, सत्यम्। सुग्रीवः प्रयोजककर्ता एकवचने अस्ति, अतः क्रियापदमपि एकवचने एव भवति, अनुसरति। वने। अतः सर्वदा स्मरन्तु, तत्र परिवर्तनं केवल प्रयोज्यकर्ता क्रियापदम्। किमपि अन्यानि पदानि भवति चेत् तस्य परिवर्तनं किमपि न भवति, तेषां परिवर्तनं किमपि तत्र न भवन्ति एव। वने वने इत्येव तिष्ठति। प्रयोजककर्ता तत्र सुग्रीवः प्रथमा विभक्त्यां भवति, वानराः प्रयोज्यकर्ता द्वितीया विभक्त्यां भवति। सञ्चरन्ति इति क्रियापदं प्रयोजककर्ता कस्मिन् वचने अस्ति इति दृष्ट्वा निर्णयं कुर्वन्तु। सुग्रीवः इति एकवचने अस्ति, अतः सञ्चारयति इति एव भवति। सुग्रीवाः इति अस्ति चेत् सञ्चारयन्ति, किन्तु सुग्रीवः, अतः सञ्चारयति इति एव। सम्यक्। रुक्मिणी महोदय। हनुमान् औषधं प्राप्तुम् अटति। सुषेणः हनुमन्तम् औषधं प्राप्तुम् अटयति। पट् इति धातुः किं भवति? आटयति। ह्रस्वाकारः दीर्घाकारं
रूपं पट् इति धातुः पाट् इति भवति किल, पाठयति वृद्धिः भवति पाठयति अकारस्य तादृशम् अट् आट् आटयति। पाठयति that आदिवृद्धि इति उच्यते किं न किं तत्र न ओके न अहं न सम्यक् श्रुतवती, किम् उक्तवती? that आदिवृद्धि इति उच्यते न आदिवृद्धि इति तत्र that is not the name for it. Okay. तत्र केवलं वृद्धिकार्यं भवति तावदेव. That's all. Yeah. Okay. No, but the vridhikaryam, the prathama akare bhavati. So I thought maybe उपधावर्णः अकारः अस्ति चेत् वृद्धिः भवति. Okay. अतः अस्तु. सुब्बलक्ष्मी महोदय. वानरसेन हनुमन्तम् अनुसरति सुग्रीवः. अनुसरति सुग्रीवः वानरसेन हनुमन्तमेव अस्ति. सुग्रीवः वानरसेन हनुमन्तम् अनुसारयति. वानरसेनां हनुमन्तम् अनुसारयति. वानरसेनां हनुमन्तम् अनुसारयति. धन्यवादः. धन्यवादः. किमपि संशयः अस्ति वा? क्षम्यताम्. अतः सर्वे अपि क्रियापदानि किम् इति स्मरन्तु. तत्र इट्स् अप् टु यू. अनिजन्तरूपं स्मर्तुम् इच्छन्ति चेत् अनिजन्तरूपं क्रियापदानि स्मरन्तु, नो चेत् निजन्तरूपं क्रियापदानि स्मरन्तु. अनिजन्तरूपं सरलः भवति. वि आर् सो यूस्ड टु सामान्य लट्लकाररूपाणि. अतः if you want to remember, you can remember the anijanta rupani. अतः गच्छति, आगच्छति, याति, प्राप्नोति, सञ्चरन्ति, अटति, अनुसरति सर्वे अपि गत्यर्थक क्रियापदानि. अतः प्रयोज्यकर्तारः अपि द्वितीयायां भवति. बुद्ध्यर्थकदातवः. विभूति महोदय. शिष्यः श्लोकार्थं बोधति गुरुः. गुरुः शिष्यं श्लोकार्थेन बोधयति. श्लोकार्थम् एव. बुद्ध्यर्थकदातवः क्रियापदं किमपि अस्ति चेदपि तत्र प्रयोज्यकर्ता द्वितीयायामेव भवति. अतः श्लोकार्थम् इति किमपि परिवर्तनं नास्ति तत्र. केवलं तत्र प्रयोजककर्ता प्रथमा, प्रयोज्यकर्ता शिष्यः द्वितीयायां भवति. किमर्थं द्वितीयायां प्रयोज्यकर्ता भवति इत्युक्ते तत्र बोधति इति अस्ति. बोधति इति क्रियापदं बुद्ध्यर्थक क्रियापदम्. अतः एव अतः क्रियापदमेव निर्णयं करोति तत्र प्रयोजककर्ता द्वितीयायां भवति वा तृतीयायां भवति वा इति. The teacher is making the disciple understand the meaning of the slokas. Bodhayati means making him understand. Making him understand. धन्यवादः. धन्यवादः. शुकु महोदय. अर्जुनः गीतां बोधति. कृष्णः अर्जुनं गीतां बोधयति. सुब्बलक्ष्मी महोदय क्षम्यताम्. कुमारः मन्त्रार्थं वेत्ति. गणेशः.
वेत्ति वेत्ति न जानामि गणेशः कुमारं मन्त्रार्थं वेत्ति न जानामि महोदय विद् इति धातुः तत्र आम् वेदयति वा सम्यक् वेदयति वेदयति गणेशः कुमारं मन्त्रार्थं वेदयति वेदयति सम्यक् धन्यवादः विभूति महोदय शङ्करः शिवं विषयं ज्ञापयति जानाति ज्ञापयति तो शङ्करः इज प्रयोजककर्ता शिव इज प्रयोज्यकर्ता ज्ञापयति इति क्रियापदं प्रयोजककर्ता शङ्करः अनुसरति प्रयोजककर्तारं कर्तारम् अनुसरति विषयं कर्मपदं तो शंकर is making Shiva understand the subject to know something Vishaya him to know Vishaya means subject something like some subject is making him to know the subject subject but Shiva Shankara both are same I realized when I was reading that statement I realized why did I put it this way परन्तु शिवः शङ्करः तत्र भगवान् इति नास्ति भगवान् इति नास्ति but still शीला सर्वम् अवगच्छति मातामही शीलां सर्वम् अवगमयति grandmother makes Sheila know everything. I wish I had to know or to understand everything. I want my grandmother now. Ahamapi grandmother eva, pitamahi eva, parantu. You never know, Mahoday. You become the role model for your grandkids. Subbalakshmi Mahoday. So, atah tatra buddhyartakah क्रियापदानि जानन्तु बोधति वेति जानाति अवगच्छति एतेषु किमपि क्रियापदम् अत्र वाक्ये दृश्यते चेत् तत्र प्रयोज्यकर्ता द्वितीयायां भवति इति शुभलक्ष्मी महोदय भग्नहस्तः अनुजः क्षीरं पिबति अग्रजः पिबति भोजनं पाययति अग्रजः भग्नहस्तम् अनुजं क्षीरं पाययति सम्यक् अत्र भग्नहस्तः इति विशेषणम् अस्ति अनुजः विशेष्यं भग्नहस्तः विशेषणम् आम् विभूति महोदय अतिथिः फलरसं पीबति भगिनी भगिनी अतिथिं फलरसं पाययति भगिनी प्रयोजककर्ता अतिथिं प्रयोज्यकर्ता फलरसं कर्मपदं पाययति क्रियापदं प्रयोजककर्तारम् अनुसरति
The sister is making the guest drink fruit juice. सम्यक्, धन्यवादः. धन्यवादः. रुक्मिणी महोदय. युवती मधुरम् अश्नाति. अग्रजा युवतीं मधुरम् अश्नाति. अश् धातुः. अश् धातुः आशयति. अत्र उपधावर्णः अकारः, अतः वृद्धिः भवति, अतः अश्. आशयति अयति निजन्त प्रत्यय तत्र. सो आशयति. सम्यक्. आशयति. अश् यथा पट् पाट् इति भवति तादृशम् अश् आश् इति भवति. उपधावर्णः अकारस्य वृद्धिः भवति, तदनन्तरम् आयति योजयतु. अश् योगः आश् इति भवति, तदनन्तरम् आयति योजयित्वा आशयति. अस्तु, सुबलक्ष्मी महोदय. मम लेप्टाप् किञ्चित् टच् सेन्सिटिव् अस्ति. एकवारम् अपि करोति अपि न भवति, किन्तु अस्तु वदतु. वृषभाः सस्यानि भक्षन्ति. कृषकः वृषभान्. कृषकः वृषभान् सस्यानि भक्षयन्ति. भक्षयन्ति. कृषकः एकवचने अस्ति, भक्षयति. भक्षयति. तत्र उपधावर्णः अकारः नास्ति, तत्र ककारः एव उपधावर्णः, अतः तस्य वृद्धिः न भवति, अतः भक्षयति. महोदय, पूर्ववाक्यम् अनुजा युवती एव अस्ति, युवतीं खलु तत्र? तत्र अनुस्वारः अस्ति, किन्तु न दृश्यते. अहं बहुवारं प्रयत्नं कृतवती, किन्तु अनुस्वारं न दृश्यते एव. किमर्थं न जानामि. नो, तत्र ईकारः अस्ति चेत् अनुस्वारं न दृश्यते महोदय. कङ्कण विषये कोऽपि प्रश्नः. I think it's getting hidden here somewhere. The anuswara is hidden. It is hidden in that. Ikare or ekare api same problem. Oh. Abhibhuti Mहोदय. बटुः मोदकं घसति. नर्मदा. नर्मदा बटु. यथा गुरुः किं भवति? द्वितीय एकवचनं. गुरुः गुरुम् इति भवति. गुरुम्. तादृशं बटुः बटुम्. नर्मदा बटुं मोदकं घासयति. सम्यक्. घासयति. महोदय, भक्षधातुः भोजनार्थकधातोः अपवादः न, I mean, it's not in the अपवादः अस्ति. प्रथमवारं प्रथमम् आदौ वयं भक्ष् धातुः भोजनार्थकधातुः सर्वाणि विषयाणि अहम् एकवारं प्रथमवारम् एव वदामि चेत् भ्रमः भवति इति कारणेन अहं न उक्तवती.
बक्ष् इति धातुः हिंसार्थे भवति चेत् तत्र द्वितीयायां भवति। तत्र वृषभ अहिंसा अर्थे भवति चेत् उदाहरणार्थं बालकः अन्नं खादति इति अस्ति, अन्नं भक्षयति भक्षति इति अस्ति चेत् माता बालकेन नो चेत् पुत्रेण अन्नं भक्षयति इति भवति। तत्र प्रयोज्यकर्ता तृतीयायां भवति। किमर्थं चेत् तत्र अहिंसा इति अर्थे भवति। अन्नं खादति तावदेव, किन्तु तत्र सस्यं, इट्स् लैक् ए लिविङ्ग् थिङ्ग् रैट्। अतः तत्र वृषभाः तत् सस्यं खादन्ति भक्षन्ति इत्युक्ते तत्र हिंसा भवति। हिंसा अर्थे भवति चेत् बक्ष् धातुः तत्र प्रयोजककर्ता प्रयोज्यकर्ता द्वितीयायां भवति। अहिंसा अर्थे भवति चेत् बक्ष् इति धातुः तत्र अस्ति चेत् तत्र प्रयोज्यकर्ता द्वितीयायां भवति। सो अहिंसा अर्थे अस्ति वा सस्यम् इति इट् इस् ट्रीटेड् लैक् इट्स् अ लिविङ्ग् प्लांट्, ऐ मीन् अतः तस्य हिंसा करोति वृषभाः खादित्वा, ऐ मीन् भक्षित्वा। अतः तस्मिन् अर्थे तत्र द्वितीयायां भवति प्रयोज्यकर्ता। अत्र स्लैड् मध्ये अहम् अत्र अस्ति, एतस्मिन् स्लैड् मध्ये तत्र अस्ति। सो तृतीयायां कदा भवति इत्युक्ते भक्षयति इति अहिंसा अर्थे तृतीयायां भवति, किन्तु हिंसा अर्थे भक्षयति इति द्वितीयायां भवति। वयम् अनन्तरम् अहं वक्तुम् इष्टवती, प्रथमवारमेव सर्वान् विषयान् ज्ञातुम् इच्छन्ति चेत् भ्रमः भवति इति कारणेन अहं न स्मृतवती फ्रम् द पूर्वकक्षायां भवत्या उक्तम् इति अहं स्मृतवती। घासयति अर्थ सेम् थिङ्ग्, भक्षयति घासयति महोदय, मोदकमपि it's from some living thing only, parantu it's 3 steps removed. No, see, modakam api all cooking things from living things only. I mean, from living things, but not directly. Not directly. It's 3 steps removed. So, God, Panini thought about all this. Wow. Wow. He must have spent his lifetime thinking about this grammar. Who created the Nijanta Rupas? He saha eva. सः श्रुतवान्, अतः तस्य व्याकरणमपि लिखितवान्। अतः शब्दकर्मक धातवः, शब्दकर्म इत्युक्ते शब्दः, एतेषु किमपि शब्दः कर्मपदे अस्ति चेत् तत्रापि प्रयोज्यकर्ता द्वितीयायां भवति। किन्तु शब्दकर्म शब्द ज्ञानं मास्तु, तत्र केवलं 3 धातवः एव। एतेषु किमपि धातुः तत्र वाक्ये दृश्यते चेत् तत्र प्रयोज्यकर्ता द्वितीयायां भवति इति स्मरन्तु। किमर्थं चेत् अत्र श्लोकम् अत्र बुद्ध्यर्थके अपि वयं यदा अत्र पश्यामः चेत् श्लोकः इति अस्ति, कर्मपदं श्लोकः एव, किन्तु शब्दकर्मापि अत्र श्लोकः इति अस्ति। अतः भ्रमः भवति। अतः क्रियापदं जानन्तु, के क्रियापदानि बुद्ध्यर्थके सन्ति, के क्रियापदानि तत्र
शब्दकर्म के अस्ति इति जानन्तु। केवलं त्रयः धातवः एव, अदि, योगः इ, पट् धातुः, श्रु धातुः। एतेषु किमपि एकः अपि वाक्ये दृश्यते चेत् तत्रापि प्रयोज्यकर्ता द्वितीयायां भवति। अस्तु, इदानीं रुक्मिणी महोदय भवत्याः अवसरः वा? अहं चिन्तयामि, यस् आं महोदय। अस्तु, वदतु। छात्रः वेदम् अधीते, आचार्यः छात्रं वेदं ह्रस्वकारः दीर्घं भवति। नो, दिस् इस् अ स्पेशल् धातु। अत्र ईति धातुः नित्य उपसर्गः भवति, अदि भवति। अस्तु अस्तु, सो अध्ययनं, नो मै गाड् न स्मरामि महोदय। अत्र यन् सन्धि भवति, अतः अध्यापयति। अध्यापयति। अधीते इत्यस्य निजन्तरूपम् अध्यापयति। अत्र अध्यापकः अध्यापिका इति अस्ति किल? अस्तु अस्तु, अध्यापयति। अस्तु, सुब्बलक्ष्मी महोदय। बालकः पद्यं पठति। पिता बालकं पद्यं पाठयति। शब्दकर्म धातुः। धन्यवादः। विभूति महोदय। महोदय अन्म्यूट् करोति वा? मातुलानि गीतं शृणोति विमला। विमला मातुलानि इत्युक्ते आंटी। मातुलः अंकल, मातुलानि आंटी। मातुलानिं गीतं श्रावयति। सम्यक्, श्रावयति। श्रावयति। तत्रापि अनुस्वारः अस्ति, किन्तु न दृश्यते। मातुलानीं तत्र अनुस्वारः अस्ति। विमला। धन्यवादः महोदय। धन्यवादः। रुकु महोदय। सो अत्र के क्रियापदानि इत्युक्ते केवलं त्रयः एव, त्रीणि क्रियापदानि एव। अधीते, पठति, शृणोति। एतेषु किमपि एक क्रियापदमपि वाक्ये अस्ति चेत् तत्र सर्वदा प्रयोज्यकर्ता द्वितीयायां भवति। अतः एतदेव स्मरन्तु, एतानि क्रियापदानि स्मरन्तु। अनिजन्ताः अकर्मकदातवः यत्र प्रयुक्ताः तादृशेषु वाक्येषु कर्मपदं न भवति एव। अकर्मकः इति अस्ति चेत् तत्र कर्मपदं नास्ति इत्येव अर्थः। अतः यदा ते च धातवः निजन्ताः भवन्ति तदा तेन युक्तानि वाक्यानि सकर्मकानि भवन्ति। अतः तत्र निजन्ते, किन्तु निजन्ते सर्वाणि अपि सकर्मकानि भवन्ति। अकर्मक अपि तत्र सकर्मक इति भवन्ति। तन्नाम प्रयोजकर्तुः द्वितीयायां भवति। सामान्यतया अकर्मक इत्युक्ते तत्र कर्मपदमेव न भवति, किन्तु निजन्ते तादृशं नास्ति। तत्र सर्वे अपि सकर्मकानि इति भवन्ति। तादृशम् एकः नियमः अस्ति इति कारणेन
तत्र कर्मपदं भवति। अकर्मकधातुः अस्ति चेदपि निजन्ते तत्र द्वितीयायां भवति प्रयोज्य कर्तुः। एतद् एषः विषयः मुख्यः विषयः, अतः स्मरन्तु। निजन्ते सकर्मकानि भवन्ति, अतः प्रयोज्यकर्तुः द्वितीयायां भवति इति स्मरन्तु। मम अवसरः महोदय। वदतु महोदय। वृद्धः उपविशति, युवकः वृद्धम् उपवेशयति। अत्र विश् धातुः विश् वेश् इति भवति। अयति योजयतु, वेशयति, उपसर्गः अनन्तरं योजयतु, अतः उपवेशयति। सम्यक्। सुबलक्ष्मी महोदय। वृक्षः वर्धते, कृषिकः वर्धते इति अकर्मकधातुः। कृषिकः वृक्षं वर्धयते। कृषिकः वृक्षं वर्धयते। तत्र णिच् प्रयोगे परस्मैपदे एव स्वीकर्तव्यं। वर्धयति, क्षम्यताम्। न तादृशं नास्ति। तत्र 98% of the dhatus in nijanta are ubhayapadiनः। so vardayati api samyak eva, vardayate api samyak eva। केवलं चत्वारः धातवः तेषु एव सर्वदा परस्मैपदी एव भवति। अस्तु। के धातवः इति कोऽपि स्मरन्ति वा? रम रम 4 धातुस् सर्वदा निजन्ते परस्मैपदी एव भवति। अन्यः अस्ति स्मृ एव वा? स्मृ नास् इति अस्ति। नश् धातुः अस्ति, नश् धातुः अस्ति। स्मृ अस्ति, अतः न स्मृ नास्ति। श्रु धातु, not स्मृ। Oh my God, नन्दस्मरामि। No. Forgot. कंप, युद्ध, तदनन्तरं दृश्, दृश्, नश्, कंप, युद्ध। चत्वारः धातवः सर्वदा स्मरन्तु, केवलं परस्मैपदी रूपमेव। पुनरेकवारं वदतु महोदय कृपया। कंप, कंप, दृश्, नश्, युद्ध। युद्ध, ओके। धन्यवादः महोदय। अस्तु। अतः वर्धते, वर्धयति इति सम्यक् एव, वर्धयते इति अपि सम्यक् एव। But we always use parasmaipadi so that we don't make any mistake. बंद कंप लंब। No महोदय। दृश्, कंप, युद्ध। I think अत्र एकनिमिषम्। फस्ट् स्लैड् तत्र उभयपदिनः विषये अस्ति। तत्र चत्वारः
धातवः अहं लिखामि अपवादः बन्द कंप लंब कंपते बन्दते लंबते अच्छा बन्दते न महोदय सन्नन्ते वा तादृशं निजन्ते नास्ति किल अत्र एकनिमिषं That's तत्रैव what I गत्वा thought. पश्यामि no 4 dhatus is दृश्य कंप नश युद्ध चत्वारः डिसेंबर् 11th एव किल क्लास् 15 no क्लास् 14 वीडियो इति चिन्तयामि प्रथम तत्र स्लैड् दृ क्षम्यतां धृ धातुः नश् कम्पि युद्ध धारयति नाट् दृश् धातु क्षम्यतां धृ धातुः धृ नश् कम्प युद्ध सर्वदा परस्मैपदी रूपाणि एव Brahmah asti Mahodaya. I even reviewed it, but I can't remember. Sparanam bahu katinam for me. No, you can remember it in some order, Mahodaya, like think somebody drew is there. युद्धं कर्तुं समये किं भवति नाशनमेव भवति इति चिन्तयतु युद्धं कर्तुं समये सर्वे अपि वीराः न भवन्ति कम्पनं तादृशं किमपि स्टोरि बिल्ड् कुर्वन्तु युद्धं कर्तुं समये कम्पते नो चेत् तत्र नाशनमपि भवति तादृशं किमपि Bayati dharayati. See, parantu the rupani vayam jnatamantah eva. Dharayati, nasayati, kampayati. Sarvani rupani jnatavantah. Parantu niyamaha ke iti prashna asti chet nasmarami. I have written gam nam bhram ram akarottaram sanyoga asti tarhi a na bhavati gacchati gamayati namati namayati bhramati bhramayati ramate ramayati and then bandate bandayati kampate kampayati lambate lambayati, but this I have not written. So it's in first class slide, Nijanta first class slide. So Ramayati iti Ramayate api sadhu eva? Sadhu eva. Okay. So अत्रैव स्थगयामः समयः अतीतः प्रार्थनाश्लोकम् उक्त्वा समापयामः कोऽपि वदति वा भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः ॐ श्री गुरुभ्यो नमः हरिः ओम् धन्यवादः महोदय धन्यवादः शुभरात्रि महोदय
आगामिवासरे कक्षा अस्ति वा? आ,